तान्तु वो जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यनगरस्तंभाः चत्वारो हरिबाहवः। काव्य प्रकाशे काव्यस्य त्रयः भेदाः कृताः। ध्वनिः, गुणीभूत व्यंग्यम, चित्रं च। एतेषां भेदानां मूलभूतः आधारः वर्तते आन्तरालिकः व्यङ्ग्यार्थः। पूर्वं वाच्यार्थः प्रतीयते, तदनन्तरं कश्चन व्यङ्ग्यार्थः प्रतीयते, अन्ते सर्वत्र रसस्य भावस्य वा प्रतीतिः भवति। अर्थप्रतीतेः एष क्रमः सर्वत्र स्वीकृतः वर्तते। पूर्वं वाच्यार्थज्ञानं, पुनः व्यङ्ग्यार्थज्ञानं, पुनश्च पर्यन्ते रसस्य भावस्य वा ज्ञानं भवति। तत्र मध्यवर्ती व्यङ्ग्यार्थः यदा वाच्यात् चमत्कारी भवति तदा तत्र ध्वनिकाव्यम् इति व्यवस्था कृता वर्तते। यदि मध्यवर्ती व्यङ्ग्यार्थः वाच्यात् चमत्कारी न भवति तदा तत्र गुणीभूत व्यङ्ग्य काव्यस्य व्यवस्था कृता वर्तते। किन्तु यत्र व्यङ्ग्यार्थे कवेः तात्पर्यं न भवति, तात्पर्य विषयता व्यङ्ग्यार्थे न भवति, तत्र व्यङ्ग्यस्य अस्फुटत्वं तथाविधं भवति, येन तत्र चित्रकाव्यस्य व्यवस्था कृता वर्तते। चित्रकाव्ये वाचक शब्दः एव अथवा वाच्यार्थः एव चमत्कारी भवति मुख्यरूपेण। एवं काव्यस्य त्रैविध्यं यत् प्रतिपादितं तस्य मूलभूतः आधारः वर्तते व्यङ्ग्यार्थः, यः मध्ये भवति। तत्र ध्वनिकाव्यस्य स्वरूपं काव्यप्रकाशकृता एवं प्रतिपादितम्। इदमुत्तममतिशयिनी व्यङ्ग्ये वाच्याध्वनिर्बुधैः कथितः। अत्र इदम् इति पदेन काव्यं गृह्यते। इदं यत् काव्यं वर्तते तत् अस्ति संज्ञी। संज्ञा तस्य क्रियते ध्वनिः इति। इदं काव्यं ध्वनिः ध्वनिसंज्ञकं भवति। पुनश्च काव्यस्य एका अपरापि संज्ञा कृता वर्तते। सा संज्ञा अस्ति उत्तमम् इति। एवं अत्र काव्यस्य द्वे संज्ञे स्तः, उत्तममिति, ध्वनिः इति। इदं काव्यम् उत्तमम् इति ध्वनिश्च इति कथितम् इति सारं भवति। कारिकायां ध्वनिः इति पदं पुल्लिङ्गे वर्तते, तदनुसारेण
कथितः इत्यत्र क्रियायामपि पुंस्त्वम् एव प्रयुक्तं वर्तते। तर्हि प्रश्नः भवति, कदा काव्यं ध्वनिसंज्ञकम् उत्तमसंज्ञकं वा भवति? तर्हि उच्यते व्यङ्ग्ये अतिशयिनी सति। अतिशयः अस्ति अस्मिन् इति अतिशयी, तस्मिन् अतिशयिनी व्यङ्ग्ये सति। यदा व्यङ्ग्यार्थः अतिशयवान् भवति। अत्र व्यङ्ग्यार्थे अतिशयः चमत्कारित्वेन वर्तते। अतः फलितः अर्थः भवति व्यङ्ग्ये चमत्कारिणी सति। यत्र व्यङ्ग्यार्थः चमत्कारी भवति, अतिशय पदार्थः सापेक्षः। कस्मात् अतिशयः व्यङ्ग्ये भवति इति शङ्कायाम् उच्यते वाच्यात्। यः वाच्यार्थः वर्तते तदपेक्षया एव अतिशयः व्यङ्ग्यार्थे विवक्षितः। तर्हि अर्थः जातः वाच्य सापेक्षातिशय वदव्यङ्ग्यकं काव्यं ध्वनिः कथितः ध्वनिसंज्ञकं भवति। वाच्ये अपि चमत्कारस्य निषेधः न क्रियते, अपितु वाच्यापेक्षया चमत्कारातिशयः यदा व्यङ्ग्यार्थे भवति तदैव उत्तमं काव्यं स्वीकर्तुं शक्यते। अत्र यद्यपि नोक्तं यत् कस्मिन् व्यङ्ग्ये चमत्कारिणी सति अतिशयिनी सति, किन्तु अभिनवगुप्तादीनां रसगंगाधरकारादीनां च सिद्धान्तस्य विलोकनेन प्रतीयते यत् अत्र व्यङ्ग्यपदम् आन्तरालिकं व्यङ्ग्यं बोधयति। अतः भवति यस्मिन् काव्ये वाच्यापेक्षया आन्तरालिकं व्यङ्ग्यम् अतिशयवत् चमत्कारवत् भवति, चमत्कारजनकं भवति, तत् काव्यं ध्वनिः कथितः एवं च उत्तमम् इत्यपि कथितम्। कारिकायां प्रयुक्तस्य इदमिति पदस्य विवरणं वृत्तौ विधीयते। इदम् इति काव्यम्। इदं शब्देन अत्र काव्यं ग्राह्यम्। पुनः कारिकायां बुधैः इति पदं प्रयुक्तम्। काव्यविशेषस्य ध्वनिसंज्ञा या कृता वर्तते तत्र प्रमाणम् अस्ति। संज्ञायाः प्रामाणिकतां बोधयितुं बुधै इति पदं प्रयुक्तम्। तर्हि अत्र बुधपदेन के ग्राह्याः? तर्हि विवक्षितः अर्थः अत्र वर्तते वैयाकरणमतानुसारिणः आलंकारिकाः अर्थात ध्वनिवादिनः बुधपदेन अत्र ग्राह्याः सन्ति। एवं
यैः आलङ्कारिकैः काव्यविशेषस्य ध्वनिसंज्ञा क्रियते तत्र बुधत्वं भवेत्, ज्ञानं भवेत्। तत्र ज्ञानं व्याकरणविषयकम् अलङ्कारविषयकं च इति उभयं विवक्षितम्। सर्वेषां ज्ञानानां सर्वासां विद्यानां वा मूलभूतं व्याकरणं भवति। अतः बुधत्वसमानाधिकरणम् एव शास्त्रान्तर्विज्ञानं भवितुम् अर्हति। अतः सामान्येन बुधपदस्य प्रवृत्तिनिमित्तं यत् बुधत्वं वर्तते तद् वस्तुतः व्याकरणशास्त्रज्ञानं वर्तते। अतः पूर्वं बुधपदस्य प्रवृत्तिनिमित्तं वृत्त्या दर्श्यते। बुधैः वैयाकरणैः प्रधानभूतस्फोटरूपव्यङ्ग्यव्यञ्जकस्य शब्दस्य ध्वनिरिति व्यवहारः कृतः। अत्र उच्यते यत् पूर्वं यत्र कुत्रापि शास्त्रे बुधपदेन वैयाकरणाः गृह्यन्ते एव व्याकरणमूलत्वात् सर्वविद्यानाम्। अतः पूर्वं मम्मटेन उच्यते बुधैः वैयाकरणैः इति। ये व्याकरणं विदन्ति पठन्ति तत्रापि वेदनार्थकः एव प्रत्ययः मुख्यरूपेण ग्राह्यः। यः व्याकरणम् अधीते सोपि वैयाकरणः वक्तुं शक्यते। एवं यः वेद सोपि वैयाकरणः भवति। अतः अत्र अध्ययनपूर्वकं ज्ञानं यस्मिन् भवति, व्याकरणशास्त्राध्ययनपूर्वकं यत्र ज्ञानं भवति स एव वस्तुतः वैयाकरणः बुधः इति वक्तुं शक्यते। तर्हि वैयाकरणाः ये सन्ति ते ध्वनिपदं प्रयुक्तवन्तः। तत्र ध्वनिशब्दस्य प्रयोगः वैयाकरणैः कस्मिन्नर्थे कृतः इति प्रश्ने सति उत्तरं वर्तते वैयाकरणानां मते शब्दः द्विविधः भवति। एकः श्रूयमाणः श्रवणेन्द्रियगोचरः वैखरीरूपः शब्दः एकः भवति। अयं शब्दः अनित्यः वर्तते। अतः अनित्यानां श्रूयमाणानां वर्णानां ध्वनिपदवाच्यानां येषां वर्णानां समूहः क्षणिकत्वेन भवितुं नार्हति। अतः इदम् एकं पदं वर्तते, इदम् एकं वाक्यं वर्तते इति ज्ञानं न संभवति। ज्ञानं हि विषयं विना न भवति। किन्तु ज्ञानं भवति गौः इति एकं पदं। यद्यपि तत्र त्रयः वर्णाः सन्ति, ग औ विसर्ग इति, अतः
ईसा एते वर्णाः ध्वनिरूपाः वर्णाः श्रूयमानाः क्षणिकाः सन्ति। येषाम् अत्र समूहः न संभवति। अतः समूहाभावेन एकं पदम् इति ज्ञानं भवितुं नार्हति, यतो हि समूहरूपः यत्र एकत्वं भवति स विषयः एव अत्र नास्ति। अतः विषयाभावेन एकं पदम् एवमेव रामो गच्छति इति एकं वाक्यम् इति यः अनुभवः स न संभवति। अतः वैयाकरणैः कश्चन अन्यः स्फोटनामकः शब्दः स्वीक्रियते। स स्फोटनामकः शब्दः नित्यः वर्तते। स वस्तुतः स्फटिकवत् एक एव वर्तते, किन्तु व्यंजक ध्वन्युपरागात् स भिन्न भिन्न इव प्रतीयते। पदस्फोटः, वाक्यस्फोटः, वर्णस्फोटः इत्यादि रूपेण। यथा स्फटिक प्रस्तरः पुष्पाणां रक्तादिवर्णानां सन्निधिवशात् कदाचित् रक्तः, कदाचित् पीतः, कदाचित् च श्वेतः प्रतीयते, तथैव असौ स्फोटः व्यंजक वर्णोपराग रक्तः तेन रूषितः एव प्रतीतः भवति। स स्फोटः नित्यः। तस्य स्फोट इति नामकरणस्य सार्थक्यं वर्तते, यतो हि अस्मात् अर्थः स्फुटति। अर्थवाचकत्वं वैयाकरणैः स्फोटात्मके एव शब्दे स्वीक्रियते। अतः द्विधा तैः शब्दः स्वीक्रियते। एकः शब्दः वर्तते श्रूयमानः अनित्यः ध्वनिपदवाच्यः अस्ति। अपरः तेन श्रूयमानेन अनित्येन शब्देन अभिव्यक्तः स्फोटरूपः स्फोटनामकः शब्दः कश्चन भवति। एतौ द्वौ शब्दौ भवतः इत्यत्र महाभाष्यं प्रमाणं वर्तते। तत्र हि शब्दस्य लक्षणद्वयं कृतं वर्तते। तत्र स्फोटात्मकस्य शब्दस्य लक्षणं कृतं येनोच्चारितेन सास्नालाङ्गूलककुदखुरविषाणिनां सम्प्रत्ययः भवति, स शब्दः। अत्र उच्चारितेन इत्यस्य अर्थः प्रदीपे प्रकाशितेन इति कृतम्। अर्थात् श्रूयमानेन ध्वनिना यः प्रकाशितः भवति, यस्माच्च सास्नालाङ्गूलादिमतां बोधः भवति, स स्फोटात्मकः शब्दः वर्तते। पुनश्च लोके एवं च लोकानुसारिणि न्यायवैशेषिकदर्शने श्रूयमाणः वैखरीरूपः एव शब्दः स्वीक्रियते। अतः तदाश्रित्य अथवा प्रतीतपदार्थको लोके ध्वनिः शब्दः इति प्रतिपादितम्। अवङ्गस्फोटायनस्य इति सूत्रमपि स्फोटस्य सत्तां द्योतयति।
यतो हि स्फोटस्य स्वीकारेण तस्याचार्यविशेषस्य स्फोटायन इति संज्ञा इति शब्दविदां मतं वर्तते। अत्र स्फोटशब्दः योगरूढ़ः वर्तते पंकजशब्दवत्। अतः यस्मात् अर्थः स्फुटति स शब्दः स्फोटः अस्ति। स स्फोटः व्यज्यते तस्य व्यञ्जकः वर्तते श्रूयमानः शब्दः। अतएव मम्मटेन उच्यते प्रधानभूतः यः वर्तते अथवा प्रधानभूतं यत् वर्तते स्फोटरूपं व्यङ्ग्यं तस्य व्यञ्जकः यः वर्तते शब्दः वैखरीरूपः तस्य ध्वनिः इति वैयाकरणैः व्यवहारः कृतः, ध्वनिशब्देन व्यवहृतः। तत्र ध्वनिरिति कथं नाम, यतो हि श्रूयमानः शब्दः ध्वनति व्यनक्ति स्फोटं व्यञ्जनया बोधयति। तस्मात् कारणात् ध्वनिपदेन स वैखरीरूपः शब्दः स्फोट ध्वनिशब्देन उक्तः। एतस्मिन् वैखरीरूपे शब्दे यस्य स्फोटस्य व्यञ्जकत्वं भवति प्रकाशकत्वं भवति स स्फोटः प्रधानं भवति। अत्र स्फोटे प्राधान्यं नाम अर्थबोधकत्वं वर्तते। स्फोटे प्राधान्यस्य कारणम् अस्ति अर्थबोधकत्वं। वैयाकरणैः अर्थबोधकता वृत्त्याश्रयता वृत्तीनां यभिधादीनाम् आश्रयत्वं स्फोटे स्वीक्रियते। अतः अर्थबोधकत्वेन वृत्त्याश्रयत्वेन नित्यत्वेन च प्रधानभूतः यः स्फोटः वर्तते तद्रूपं यदस्ति व्यङ्ग्यं तस्य व्यङ्ग्यस्य व्यञ्जकः यः वर्तते वैखरीरूपः शब्दः तस्य ध्वनि इति व्यवहारः कृतः। एवं वैयाकरणमते स्फोटव्यञ्जकः प्रधानभूतस्फोटव्यञ्जकः शब्दः ध्वनिशब्देन कथितः। किन्तु किं काव्यप्रकाशेऽपि स एव स्फोटव्यञ्जकः शब्दः ध्वनिरिति पदेन व्यवह्रियते इति प्रश्नस्तु न भवति। यतो हि काव्यप्रकाशः काव्यं प्रकाशयति। अतः वदति काव्यम् अत्र काव्यविशेषः अत्र ध्वनिरिति उच्यते। अतः अग्रिमा वृत्तिः अस्ति। ततः तन्मतानुसारिभिः अन्यैः अपि न्यगभावितवाच्य व्यङ्ग्यव्यञ्जनक्षमस्य शब्दार्थयुगलस्य। तदनन्तरं यदा वैयाकरणैः स्फोटव्यञ्जके वैखरीरूपे शब्दे ध्वनिपदेन व्यवहारः कृतः अतः तदनन्तरं तेषां वैयाकरणानां मतम् अनुसर्तुं वर्तते शीलं येषां तैः तन्मतानुसारिभिः अन्यैः अपि आलङ्कारिकैः ध्वनिवादिभिः आनन्दवर्धनप्रभृतिभिः अपि ध्वनिरिति व्यवहारः कृतः। कस्य
तशब्दार्थयुगलस्य शब्दार्थयुगलरूपं यत् काव्यं वर्तते तस्य काव्यस्यापि ध्वनिरिति व्यवहारः कृतः। वृत्तिग्रन्थे इतः पूर्ववाक्ये ध्वनिरिति व्यवहारः कृतः इति यत् वर्तते तत् अत्रापि वाक्ये योजनीयम्। तेन अर्थः भवति यत् वैयाकरणमतानुसारिभिः अन्यैः शब्दार्थयुगलस्य अर्थात काव्यस्य ध्वनिशब्देन व्यवहारः कृतः। एवं वैयाकरणानां ध्वनिपदार्थः भिन्नः, आलङ्कारिकाणां ध्वनिपदार्थः भिन्नः। वैयाकरणानां ध्वनिपदार्थः स्फोटव्यञ्जकः वैखरीरूपः शब्दः वर्तते। एवं च आलङ्कारिकाणां मते काव्यं वर्तते ध्वनिपदार्थः। अतः कारिकायां प्रयुक्तस्य बुधैः इति पदस्य वैयाकरणानुसारिभिः आलङ्कारिकैः इत्यर्थः करणीयः। तथैव ध्वन्यालोकस्य ध्वनिलक्षणेपि सूरिभिः कथितः इति उक्तं। मम्मटेन तु अत्र बुधैः इति उक्तम्। अत्र प्रश्नः भवति कीदृशस्य शब्दार्थयुगलस्य वैयाकरणमतानुसारिभिः अलङ्कारिकैः ध्वनिरिति व्यवहारः कृतः। तर्हि विशेषणं दीयते न सर्वस्य काव्यस्य अपितु तस्य काव्यस्य यत् काव्यं प्रधानं व्यङ्ग्यार्थं व्यनक्ति। न्यग्भावितं न्यग्भावितपदेन अत्र गुणीकृतम् उपसर्जनीकृतं यत् वर्तते वाच्यं। तो न्यग्भावितम् उपसर्जनीकृतं भवति वाच्यं यत्र तादृशं यत् वर्तते व्यङ्ग्यं तस्य व्यङ्ग्यस्य व्यञ्जने व्यञ्जनया प्रकाशने यत् वर्तते क्षमं समर्थं शब्दार्थयुगलं तस्य ध्वनिरिति व्यवहारः कृतः। अत्र व्यङ्ग्यापेक्षया वाच्ये न्यग्भावः गुणीभावः विवक्षितः। न्यग्भावित इत्यनेन अत्र व्यङ्ग्ये वाच्यापेक्षया अतिशयः सूचितः। अत्र न्यग्भूत इत्यपि वक्तुं युक्तं भवेत्, किन्तु अत्र न्यग्भावित इति न्यन्तप्रयोगेन ज्ञाप्यते यत् व्यङ्ग्यबोधस्य यानि सहकारी कारणानि भवन्ति प्रकरणादीनि तैः एव प्रकरणादिभिः वाच्यस्य न्यग्भावः अत्र विवक्षितः वर्तते। प्रकरणादीनि वक्तृबोधव्यवैशिष्ट्यादीनि यानि सन्ति तानि एव वाच्यं न्यग्भावयन्ति। अतः यत्र वक्तृबोधव्यादि वैशिष्ट्येन प्रकरणादिना वा व्यञ्जनायाः सहकारिणा वाच्यं न्यग्भावितं भवति गुणीकृतं भवति
तादृशं यत् तद् यद् वर्तते व्यङ्ग्यं तस्य व्यङ्ग्यस्य व्यञ्जने क्षमं यत् वर्तते काव्यं शब्दार्थयुगलं तस्यैव ध्वनिरिति संज्ञा कृता वर्तते। ध्वनति इति ध्वनिः। अत्र कारिकायां ध्वनिपदस्य अर्थः काव्यम् एव अस्ति। ध्वनति शब्दार्थयुगलं ध्वनति व्यङ्ग्यार्थं प्रतिपादयति। अतएव व्यञ्जनक्षमस्य इति उक्तम्, अर्थात व्यञ्जकं शब्दार्थयुगलं ध्वनिः उच्यते। कस्य व्यञ्जकं? तो व्यङ्ग्यस्य व्यञ्जकं। कीदृशस्य व्यङ्ग्यस्य व्यञ्जकं? तो यत्र वाच्यं प्रकरणादिभिः न्यग्भावितं भवति, गुणीकृतं भवति। एवं प्रधान व्यङ्ग्य व्यञ्जकं काव्यं ध्वनि उच्यते। तत्रापि प्राधान्यं व्यङ्ग्ये वाच्यापेक्षम् एव विवक्षितम्। एवं वाच्यापेक्ष प्रधान व्यङ्ग्य व्यञ्जकं काव्यं ध्वनिः इति वैयाकरणमुतानुसारिभिः आलङ्कारिकैः प्रोक्तं कथितम् इत्यर्थः भवति। अत्र वैयाकरणानां यः ध्वनिपदार्थः वर्तते एवं च आलङ्कारिकानां यः ध्वनिपदार्थः वर्तते तत्र भेदः अस्ति, किन्तु सादृश्यं वर्तते, साम्यं वर्तते। वैयाकरणानां ध्वनिपदार्थः वैखरीरूपः शब्दः प्रधानं स्फोटरूपं व्यङ्ग्यं व्यनक्ति। एवं वैयाकरणसम्मते ध्वनिपदार्थे प्रधान व्यङ्ग्य व्यञ्जकत्वम् अस्ति। एवं काव्यविशेषः यः ध्वनिः उक्तः आलङ्कारिकैः तत्रापि प्रधान व्यङ्ग्य व्यञ्जकत्वम् अस्ति। एवं प्रधान व्यङ्ग्य व्यञ्जकत्व रूपः यः धर्मः स एव अत्र सादृश्यं वर्तते। न्यायमते हि समान धर्मः एव सादृश्यम्, अथवा मीमांसा वैयाकरण मते साधारण धर्म प्रयोज्यः संबंध विशेषः सादृश्यं पदार्थान्तरं वर्तते। तर्हि प्रधान व्यङ्ग्य व्यञ्जकत्व प्रयोज्यम् अनयोः वैयाकरणालंकारिक ध्वनिपदार्थयोः साम्यं सादृश्यं वर्तते। प्रधान व्यङ्ग्य व्यञ्जकत्वम् उभयत्र वर्तते। अतः ध्वनिपदार्थस्य भिन्नत्वेपि तत्र प्रधान व्यङ्ग्य व्यञ्जकत्वरूप धर्मस्य समानता अस्ति। एवं फलितं जातं यत् वाच्यापेक्ष प्रधान व्यङ्ग्य व्यञ्जकं शब्दार्थयुगलरूपं काव्यं वैयाकरणमतानुसारिभिः आलङ्कारिकैः ध्वनिरिति पदेन व्यवहृतम् एवं च उत्तमम् इति पदेन व्यवहृतम्। अत्र पुनः परिष्कारः अपेक्षितः भवति। अत्र व्यङ्ग्यपदेन तत्र आन्तरालिकं मध्यवर्ती एव व्यङ्ग्यं ग्राह्यम् इति पूर्वम् उक्तं,
अतः तत्र मध्यवर्ती आंतरालिक इति वा पदं निवेशनीयं। तर्हि वाच्यापेक्ष मध्यवर्ती प्रधान व्यंग्य व्यंजकम काव्यम ध्वनिः उत्तमं च उच्यते इति अर्थः वर्तते। एवं कारिकार्थं विवृत्य मम्मटः ध्वनिकाव्यम् उदाहरति। तो यथा निशेषच्युतचन्दनं स्तनतटं निर्मृष्टरागोधरो नेत्रे दूरमनञ्जने पुलकिता तन्वी तवेयं तनुः मिथ्यावादिनि दूतिबान्धवजनस्याज्ञातपीडागमे वापिं स्नातुमितो गतासि न पुनः तस्याधमस्यान्तिकम् इति पद्यम् अलङ्कारशास्त्रे प्रसिद्धतमम्। एतत् पद्यम् आश्रित्य नाना व्याख्याः प्रचलिताः सन्ति। अप्पै दीक्षितेनापि यत्र विचारितं रसगंगाधरे तु विस्तरेण विचारितम्। एवं च अन्यत्रापि अलङ्कारग्रन्थे विवेचितम् अस्ति। अस्य अर्थः प्रसिद्धः वर्तते। अत्र तात्पर्यार्थः प्रकाश्यते। काचन कलहान्तरिता नायिका वर्तते। कलहान्तरिता सा नायिका भवति या प्रसादयितुम् आगतं प्रियतमम् उपेक्षते। यदा उपेक्ष्य प्रियतमः गच्छति तदा सा पश्चात्तापम् अनुभवति। अरे अयं माम् अनिनेतुम् आगतवान्, मम चरणयोः अपि पतितवान्, किन्तु अहं मानग्रहग्रस्ता तं न स्वीकृतवती। महद्दुःखं वर्तते। एवं कलहेन या वियुक्ता भवति तो ईशा नायिका कलहान्तरिता वर्तते। सा नायिका स्वसखीं स्वप्रियतमस्य समीपं प्रेषितवती यत् तम् अनुनीय मत्समीपं त्वम् आगच्छ इति। दूतीरूपेण तस्याः सखी तस्य नायकस्य समीपं गतवती, किन्तु तया सा भुक्ता, सा तेन रमिता। पुनश्च यदा आगतवती तदा सा उक्तवती कि अहं तत्र न गतवती। तत्र विदग्धा चतुराजा कलहान्तरिता नायिका वर्तते। सा व्यञ्जनावृत्त्या संभोगचिह्नं दूत्याः संभोगचिह्नम् उद्घाटयति, बोधयति। तस्याः कलहान्तरितायाः एव वचनं वर्तते। तत्र वाच्यार्थः अस्ति यत् हे मिथ्यावादिनी, मिथ्या वक्तुं शीलं वर्तते यस्याः सा हे मिथ्यावादिनी दूती। त्वं मादृशस्य बान्धवजनस्य पीडां न जानासि। तो अज्ञातपीडागमे न ज्ञातः पीडायाः मादृश्याः सख्याः विरहजन्यव्यथायाः आगमः अनुभवः यया सा अज्ञातपीडागमा तत्सम्बुद्धौ हे अज्ञातपीडागमे।
तो बान्धवजनस्य अज्ञातपीडागमे मिथ्यावादिनी मिथ्यावचनस्वभावे हे दूति त्वम् इतः, इतः अर्थात मत, इतः इति पदेन वक्षोविन्यस्तहस्तेन सूच्यते यत् मत्सकाशात् त्वं वापिं स्नातुं गतासि, दीर्घिकां स्नातुं गतासि, पुनः किन्तु तस्य अधमस्य अन्तिकं न गतासि। असौ अधमः अस्ति, मां निरन्तरम् उपेक्षते, मां पीडयति। यः कंचन पीडयति स तु अधमः भवति, नीचः भवति। अतः उपेक्षाकरणात् माम् असौ पीडयति, अतः स अधमः वर्तते। अतः तस्य अधमस्य समीपं त्वं न गता, अपि तु वापिं स्नातुं गता। तत्र स्नानस्य चिह्नं वर्तते यत् स्तनतटं निःशेषच्युतचन्दनम् अस्ति। निःशेषेण च्युतं वर्तते, पतितं वर्तते चन्दनं, यस्मात् एतादृशं तव स्तनतटं, स्तनाग्रं, स्तनपार्श्वभागो वा वर्तते। अत्र च्युतपदम् उक्तं, क्षालितादिपदं नोक्तं। यतोहि क्षालितपदं यदि दत्तं स्यात् तदा क्षालनं स्नानेनैव सम्भवति। अतः चन्दनस्य च्युतिः स्नानेनैव सम्बद्धा स्यात्। तदा रमणस्य संभोगस्य व्यञ्जकता अत्र न स्यात्। यतोहि व्यञ्जकः हेतुः स भवति यः वस्तुतः व्यभिचारी भवति। यदि व्यञ्जकस्य हेतोः अव्यभिचारित्वं भवेत् तदा तु तत्र अनुमितिः एव प्रवर्तते हेत्वाभाषाभावात्। एवं हेत्वाभाषा असद्धेत्वाश्रितं व्यञ्जकत्वं व्यञ्जना भवति। अतः व्यङ्ग्यार्थप्रतीतिरेव न स्यात्। अतः च्युतपदम् उक्तम्, उभयत्र यथा भवेत्। तत्र स्नानपक्षे क्षालनेन चन्दनस्य च्युतिः वर्तते। पुनः निर्विष्टरागः अस्ति, निःशेषेण मृष्टः अस्ति रागः, यस्मात् ताम्बूलादिजन्यः रागः, ताम्बूलसेवनजन्यः रागः, यस्मात् एतादृशः तव अधरः वर्तते, अधरोष्ठः वर्तते। एवञ्च ते नेत्रे अनञ्जने स्तः, न अञ्जनं ययोः, नास्ति कज्जलं ययोः ते अनञ्जने स्तः। किन्तु पूर्णतया अनञ्जने न स्तः, अपि तु दूरम् एव, प्रान्तभागे एव अनञ्जने स्तः। किञ्च तव एषा या तनुः वर्तते, इयम् अद्य नवीनत्वेन अनुभूयमाना प्रत्यक्षविषयभूता या तनुः अस्ति, शरीरं वर्तते, सा पुलकिता अस्ति। इयं तनुः पुलकिता वर्तते। पुलकाः रोमाञ्चाः सञ्जाताः अस्मिन् इति पुलकिता रोमाञ्चिता अस्ति। एषा तव तनुः तन्वी वर्तते। पुरापि तन्वी कृशा आसीत्, किन्तु अद्य तु अतिशयेन कृशा वर्तते तव तनुः। यतोहि वापि स्नाने श्रमः तत्र भवेत्। तत्तन्वय्यं तनुः पुलकिता वर्तते। त्वं तस्य अधमस्य अन्तिकं न गता, त्वं मिथ्या वदसि इति
वाच्यार्थः यत्र वर्तते। एवं वाच्यार्थे निष्पन्ने सति स्नानेनैव निष्पन्ने सति स्नानम् अत्र वापिं स्नातुम् इति पदेन वाच्यं वर्तते। अतः स्तनतटयोः चन्दनस्य निःशेषच्युतिः स्नानजन्यापि संभवति। अधरोष्ठे रागस्य मृष्टता स्नानजन्यापि भवति। एवं प्रान्तभागे अंजनस्य राहित्यमपि स्नानजन्यं पुलकः अपि शैत्यवशात् स्नानजन्यः वर्तते। अत्र अतिविशेषरूपेण दशगंगाधरे व्याख्यातं वर्तते। एवं वाक्यार्थे निष्पन्ने सति तदनन्तरं दूत्याः वैशिष्ट्यं ज्ञायते। यत् एषा दूतीया वर्तते सा पुंश्चली वर्तते, असती वर्तते। प्रकरणं ज्ञायते तर्हि प्रकरणादि वैशिष्ट्यवशात् अत्र अर्थेषु व्यंजना उल्लसति। आर्थी व्यंजना, यतो हि अत्र शब्दानां परिवृत्ति सहत्वं वर्तते। आर्थ्या व्यंजनया पुनः व्यज्यते यत् त्वं तस्य एव अन्तिकं रन्तुं गतासि इति। तस्य नायकस्य समीपं त्वं रमणाय गता। एतादृशम् अत्र वस्तु यदस्ति तद् व्यज्यते। अत्र चन्दनच्युतिः रागे निर्मृष्टता, रागस्य अधरे निर्मृष्टता, नेत्रयोः प्रान्तभागे एव अंजनशून्यता एवं अनुभूयमानायां तन्व्यां तनौ पुलकश्च इति एतत् सर्वं यदस्ति तत् रमणजन्यं वर्तते। रमणेन संभोगेन एतज्जातं वर्तते। त्वं तस्य अधमस्य अन्तिकं न गतासि। अत्र व्यङ्ग्यार्थे व्यङ्ग्यपक्षे अधमपदेन नायके अधमत्वस्य कारणं वर्तते सद्यः कृतः निषिद्धः दूतीसंभोगः। अतः निषिद्ध दूतीसंभोगकरणेन जन्यं यदस्ति नायके अधमत्वं तदेव व्यञ्जनया कलहान्तरिता एषा नायिका सूचयति। अतएव वृत्तौ लिख्यते अत्र अस्मिन् पद्ये तदन्तिकमेव तस्य एव अन्तिकं त्वं रन्तुं गतासि इति प्राधान्येन अधमपदेन व्यज्यते। अत्र प्राधान्येन इति यत् पदं प्रयुक्तं तस्य व्यज्यते इति क्रियया अन्वयः कैश्चित् टीकाकृद्भिः कृतः अस्ति। अतः अधमपदेन प्राधान्येन व्यज्यते। तर्हि प्राधान्यं यत्र वाच्यापेक्षया प्राधान्यम् अत्र व्यङ्ग्यार्थे ग्राह्यम्। अधमपदेन इति उक्तं यद्यपि व्यञ्जकानि तत्र निःशेषच्युत चन्दनादीनि सन्ति, किन्तु तेषां व्यञ्जकत्वं मम्मटेन न उक्तं। तत्र कारणं वर्तते यत् अधमपदमेव
तत्र प्राधान्येन व्यञ्जकं वर्तते। एवं निःशेषच्युतचन्दनत्वादीनाम् अपेक्षया अधम पदे प्राधान्यम् अत्र द्योत्यते। अतः प्राधान्येन इति पदस्य अन्वयः अधम पदेनापि कर्तुं शक्यते इति अन्ये व्याख्यान्ति। अधम पद सहायानि एव निःशेषच्युतचन्दनत्वादीनि अत्र संभोगं व्यञ्जन्ति। अत्र व्यञ्जकानां वर्तते साधारण्यम्। अतएव पंचमोल्लासे स्वयमेव मम्मटेन प्रोक्तं यत् यानि चन्दनच्यवनादीनि अत्र कार्याणि सन्ति तानि स्नानतोऽपि सम्भवन्ति। अतः अनैकान्तिकानि एतानि सन्ति यतः अनुमितेः प्रसरः अत्र नास्ति, अपि तु व्यञ्जकत्वमेव इह वर्तते। अत्र साहित्यदर्पणकारः वदति यत् मुख्यार्थबाधः वर्तते, अतः तदन्तिकमेव गतासि इति तदन्तिकगमनरूपः अर्थः अत्र लक्ष्यार्थः वर्तते। एवं रमणरूपः यः अर्थः रन्तुम् इति पदेन प्रतिपादितः यः रमणरूपः अर्थः स एव अत्र व्यङ्ग्यार्थः वर्तते। एवं तन्मते अत्र लक्षणामूलो ध्वनिः अर्थात् लक्ष्यार्थस्य व्यञ्जकत्वं यत्र उक्तं, किन्तु एतन्न मन्यते, यतो हि अत्र वाक्यार्थः निष्पन्नः वर्तते। गंगायां घोषः इतिवत् श्रूयमान एव वाक्यार्थः बाधितः नास्ति। अतः तदन्तिकगमन विशिष्टं यदस्ति रमणं तत् अर्थात् उभयमपि तदन्तिकगमनमपि तत्प्रयोज्यं रमणमपि उभयम् अत्र व्यङ्ग्यमेव वर्तते इति सिद्धान्तः अस्ति। विशेषरूपेण अत्र अन्यत्रापि अवलोकयितुं शक्यते। इह मध्यवर्ती व्यङ्ग्यार्थः तदन्तिकगमन प्रयोज्य रमणरूपः यः व्यङ्ग्यार्थः मध्यवर्ती वर्तते स वाच्यापेक्षया चमत्कारी अस्ति। असौ व्यङ्ग्यार्थः नायिकायाः कलहान्तरितायाः नायिकायाः विप्रलम्भम् अतिशयेन व्यनक्ति। अयम् उद्दीपन विभावतां प्रतिपद्यते कि दूती एव तत्र गतवती, तेन सह संभोगं च कृतवती। अहं तु दुर्भाग्या अस्मि। एवं नायिका एवमादयः अर्थाः व्यज्यन्ते। पर्यन्ते कलहान्तरित नायिका निष्ठः निष्ठः विप्रलम्भः एव अत्र प्रतीयते। मध्ये तु अत्र दूत्याः यः परकामुकविषया या रतिः अत्र प्रतीता, सा रतिः अनुचितत्वेन रसः नास्ति, रसा भाषः वर्तते। विवरणकारः यत्र वदति यत् अत्र नायिकायाः दूतीं प्रति एवं स्ववल्लभं कामुकं प्रति असूया प्रतीयते। नायिकायाः असूयाम् अभिव्यज्य एतत् पद्यं प्राधान्येन नायिकायां
निर्वेदम एव व्यनक्ति धिक् माम् अकृतज्ञायां त्वयि विश्वासम् अधमे च तस्मिन् अनुरागम् अर्थात नायिका विचारयति कि अहमेव धिक्कार योग्या अहमेव निंदनीया अस्मि यत् यः कृतज्ञः नास्ति एतादृशे वञ्चके अहं विश्वासं कृतवती स अधमः वर्तते और तम अधमं प्रति अनुरागं विहितवती। एवं उत्तमं काव्यं ध्वनिसंज्ञकं काव्यं मम्मटेन यदुक्तं तत् अद्य विचारितम्